स्पर्शन रसन घ्राण चक्षुः श्रोत्राणि स्पर्श रस गंध वर्ण शब्दास्तदर्थाः श्रुतमनीन्द्रियस्य वनस्पत्यन्तानामेकं कृमि पिपीलिका भ्रमर मनुष्यादीनामेकैकवृत्तानि संज्ञिनः समनस्काः विग्रहगतौ कर्मयोगः अनुश्रेणी गतिः अविग्रहा जीवस्य विग्रहवती च संसारिणः प्राक् चतुर्भ्यः एकसमया विग्रहा एकं द्वौ त्रीन् वा नाहरकः सम्मूर्च्छन् गर्भोपपादा जन्म सचित् शीघ्र संवृताः सेतरां मिश्राश्चैकशस्तत्योनयः जरायुजालच पोतानां गर्भः देवनारकाणामुपपादः शेषाणां सम्मूर्च्छनम् औदारिक वैक्रीकाहार तेजस्कार्मणानि शरीराणि परं सूक्ष्म प्रदिष्टो संख्ये गुणं प्राप्त तेजसा अनंत गुणे परे अप्रतिघाते अनादि संबंधे च सर्वस्य तदादि भाज्यानि युगपदे कस्मिन्ना चतुर्भ्यः निरुपभोग मन्त्यं गर्भ सम्मोचनज माध्यं औपपादिकं वैक्रीकं लब्धि प्रत्ययञ्च तेजस्मपि शुभं विशुद्धमव्याघादि चाहारिकं प्रमत्त संयतस्यैव नारद सम्मूर्छिनो नपुंसकानि न देवाः शेषास्त्रिवेदाः औपपादिक चर्मोत्तम देहा संख्ये वर्षायुषो नपवर्त्यायुषः इति तत्त्वार्थ सूत्रे मोक्ष शास्त्रे द्वितीयोऽध्यायः। नमो नमः। रत्नशर्कराबालुका पंकधूमतमो महातमः प्रभा भूमयो घनाम्बो वाताकाश प्रतिष्ठाः सत्ताधोधः तासु त्रिंशत् पंचविंशति पंचदश दश त्रिपञ्चोनैकनरवशत सहस्राणि पञ्चचैर्यथाक्रमम् नारकानित्याशुभकर्मेष्या परिणाम देह वेदना विक्रियाः परस्परोदीरित दुःखाः संक्लिष्टासुरोदीरित दुःखाश्च प्राक् चतुर्थ्याः तेष्वेकत्रिसप्तदश सप्तदश द्वाविंशति त्रयस्त्रिंशत् सागरोपमा सत्त्वानां परास्थितिः जम्बूद्वीप लवणोदालयः शुभनामानो द्वीप समुद्राः द्विर्विष्कम्भाः पूर्वपरिक्षेपिणो वलयाकृतयः तन्मध्ये मेरुनाभिर्वृत्तो योजनशतसहस्रविष्कम्भो जम्बूद्वीपः भरत हैमवत हरिविदेह रम्य हैरण्यवतैरावतवर्षाः क्षेत्राणि तद्विभाजिनः पूर्वापरायता हिम्मत् महाहिम्मत् निषदनीव रुक्मी शिखरिणो वर्षतः पर्वताः हेमांजुन तपनीय वैडूर्य रजत हेममयाः मणि विचित्र पार्श्वा उपरि मूले च तुल्य विस्ताराः पद्म महापद्म तिकीच केसरी महापुंडरी पुंडरीका हृदास्तेषाम् उपरि प्रथमो योजन सहस्रायामस्तदर्थ विश्वम्भो हृदः दश योजनावगाहः तन्मध्ये योजनं पुष्करम् तद्विगुणत्रिगुणार्हदाः पुष्कराणि च तन्निवासिन्यो देव्यः श्री ह्रीं धृति कीर्ति बुद्धि लक्ष्म्यः पल्योपमस्थितयः ससामानिक परिशक्ताः गंगा सिन्धो रोहित द्रोहितास्य हरिद्धरिकान्ता सीता सीतोदा नारी नरकान्ता सुवर्णरूप्य पूलारक्ता रक्तोदाः सलितस्तन्मध्यगाः वयोर्वयोः पूर्वाः पूर्वगाः शेषास्त्वपरगाः चतुर्दश नदी सहस्र परिवृता गंगा सिंहादयो नद्यः भरत षड्विंशति पंचयोजन शत विस्तारः षट्चैकोनविंशति भागा योजनस्य तद्विगुण विस्तारा वर्षधर वर्षा विदेहान्ताः उत्तरा दक्षिण पुण्याः भरतैरावतीयोर्वृद्धिभासौ षट्सम्याभ्यामुत्सर्पिण्यं सर्पिणीभ्यां ताभ्याम् अपराभूमियोऽवस्थिताः एकत्रिपल्योपस्थितयो हैमवतकहारी वर्षपदेव पूर्वकाः तथोत्तराः विदेहेषु संख्ये कालाः भरतस्य विश्वम्भो जम्बूद्वीपस्य नवतिशतभागः द्विभाजकी खण्डे पुष्करार्थे च प्राङ्मानुषोत्तरान् मनुष्याः आर्यान् नेच्छाश्च भरतैरावत विदेहाः कर्मभूमयो
ऐशाना शेषाः स्पर्श रूप शब्द मनः प्रविचाराः परे प्रविचाराः भवनवासिनो सुरनां विद्युत् सुपर्णाग्नि वातस्तनितो दधि द्विदिक्कुमाराः व्यन्तराः किन्नर किंपुरुष महोरक गंधर्व यक्ष राक्षस भूत पिशाचाः ज्योतिष्काः सूर्या चंद्रमसो ग्रह नक्षत्र प्रकीर्ण तारकाश्च मेरु प्रदक्षिणा नित्य गतियो निलोके तत्कृतः काल विभागः बहिरवस्थिताः वैमानिकाः कल्पोपपन्नाः कल्पातीताश्च उपर्युपरि सौधर्मैशान सानत कुमार महेंद्र ब्रह्म ब्रह्मोत्तर लांतव कापिष्ट शुक्र महाशुक्र शकार सहस्रारी श्वानत प्राणतियो राणाचितियो नमसु ग्रैवेयकेषु विजय वै जयंत जयंता पराजितेषु सर्वार्थ सिद्धौ च स्थिति प्रभाव सुखत्युतिलेशा विशुद्धीन्द्रियावधि विषयतोऽधिकाः गति शरीर परिग्रहाभिमानतो हीनाः तीर्थ पद्म शुक्ल लेश्यादि त्रिशेषेषु रात्रैवेयकेभ्यः कल्पाः ब्रह्मलोकालया लौकान्तिकाः सारस्वतादित्य वहन्यरुण गर्दतोय तुषिता व्याबाधारिष्टाश्च विजयादिषु विचर्माः औपपादिक मनुष्येभ्यः शेषास्तिर्यत् योनयः स्थितिरसुरनां सुपर्व द्वीप शेषाणां सागरोपम त्रिपल्योपमार्थहीनमिताः सौधर्मैशानयोः सागरोपमेधिके सानत कुमार महेन्द्रयोः सप्त त्रिसप्तनवैकादश त्रयोदश पञ्चदशाधिकानि तु आर्णाच्युतादूर्ध्वमयकैकेन नवसु ग्रैवेयकेषु विजयादिषु सर्वार्थसिद्धौ च अपरापल्योपमधिकम् परतः परतः पूर्वां पूर्वानन्तरा नारकाणां च द्वितीयादिषु वर्षसहस्राणि प्रथमायां भवनेषु च व्यन्तराणां च परापल्योपमधिकम् ज्योतिष्काणां च तदष्टभागोपरा लौकान्तिकानाम् अष्टौ सागरोपमाणि सर्वेषाम् इति तत्त्वार्थसूत्रे मोक्षशास्त्रे चतुर्थोऽध्यायः। नमो नमः। अजीवकाय धर्माधर्माकाश पुद्गलाः द्रव्याणि जीवाश्च नित्यावस्थितान्यरूपाणि रूपिणः पुद्गलाः आकाशादेव द्रव्याणि निष्क्रियाणि च असंख्येयाः प्रदेशाः धर्मा धर्मैक जीवानाम् आकाशस्यानन्ताः संख्येयाश्च पुद्गलानां नाणोः लोकाकाशे वगाहः धर्मा धर्मयोः कृत्स्ने एकप्रदेशादिषु भाज्यः पुद्गलानाम् असंख्ये भागादिषु जीवानां प्रदेश संहार विसर्गाभ्यां प्रदीपवत् गतिस्थित्योपग्रहो धर्माधर्मयोरुपकारः आकाशस्यावगाहः शरीर वाङ् मनः प्राणापानाः पुद्गलानां सुख दुःख जीवित वर्णोपग्रहाश्च परस्परोपग्रहो जीवानां वर्तना परिणाम क्रियाः परत्वापरत्वे च कालस्य स्पर्श रस गंध वर्णवन्तः पुद्गलाः शब्द गंध सूक्ष्म स्थौल्य संस्थान भेद तमश्छाया तपोद्योतवन्तश्च अणवः स्कन्धाश्च भेद संघातेभ्यः उत्पद्यन्ते भेदादणुः भेद संघाताभ्यां चाक्षुषः सद्द्रव्य लक्षणम् उत्पाद्यै द्रव्ययुक्तं सत् तद्भावाव्ययं नित्यम् अर्पितानर्पित सिद्धेः स्निग्धवृक्षत्वात् बन्धः न जघन्य गुणानां गुणसाम्ये सदृशानां व्यधिकादि गुणानां तु बन्धेधिकौ पारिणामिकौ च गुणपर्यवत् द्रव्यं कालश्च सोऽनन्त समयः द्रव्याश्रया निर्गुणा गुणाः तद्भावः परिणामः इति तत्त्वार्थसूत्रे मोक्षशास्त्रे पञ्चमोऽध्यायः। नमो नमः। काय वाङ् मनः कर्मयोगः स आश्रवः शुभः पुण्यस्याशुभः पापस्य स कषाययोः साम्प्रदायिकेयपथयोः इन्द्रिय कषायव्रतक्रियाः पञ्चविंशति संख्याः पूर्वस्य भेदाः तीव्रमन्दज्ञाताज्ञात भावाधिकरण वीर्य विशेषेभ्यस्तद्विशेषः अधिकरणं जीवाः आद्यं समरं समारंभारंभ योग कृतकालिकानुवत्
कषाय विशेषैस्त्रिस्त्रिस्त्रिश्चतुश्चैकशः निर्वर्तना निक्षेप संयोग विसर्गा द्विचतुर्द्वित्रिभेदाः परम् तत्प्रदोष निम्नव मात्सर्यान्तराया साधनोपघाता ज्ञान दर्शनावरणयोः दुःख शोक तापाक्रंदन वद परिदेव नान्यात्मपरो भयस्थान्य सद्वेद्यस्य भूत कृत्यनुकंपादान सरात् संयमादि योगः शांति शौचमिति सद्वेद्यस्य केवली शुद्ध संघ धर्म देवावरणवादो दर्शन मोहस्य कषायोदया तीव्र परिणामश्चारित्र मोहस्य भवारंभ परिग्रहत्वन्नारकस्यानुषः माया तैर्ययोनस्य अल्पारंभ परिग्रहत्वं मानुषस्य स्वभाव मार्दवञ्च निशील व्रतत्वञ्च सर्वेषां सरात् संयम संयमाकाम निर्जराबाल तपांसि दैवस्य सम्यक्त्वञ्च योग वक्रता विसंवादनञ्च शुभस्य नाम्नः तद्विपरीतं शुभस्य दर्शन विशुद्धिर्विनय संपन्नता शील व्रतेष्वनतिचारो भीक्ष्ण ज्ञानोपयोग संवेदो शक्ति तस्त्याग तपसी साधु समाधि वैयावृत्य करण महदाचार्य बहुश्रुत प्रवचन भक्ति रावष्टका परिहानि मार्ग प्रभावना प्रवचन वत्सल तुमिति तीर्थकरत्वस्य तरात्मनिन्दा प्रशंसे सदसत् गुणोच्छादनोदभावने च नीचैः गोत्रस्य तद्विपर्ययो नीचैः वृत्तिरुत्सेको चोत्तरस्य विघ्नकरणमन्तरायस्य इति तत्त्वार्थसूत्रे मोक्षशास्त्रे षष्ठोऽध्यायः नमो नमः हिंसा नृतस्तेया ब्रह्म परिग्रहेभ्यो व्यर्त्यवृतं देश सर्वतोऽनुमहति तत्स्थैर्यार्थं भावनाः पञ्च वाङ्मनोबुद्धिर्यादान् निक्षेपण समित्यालोकितपानभोजनानि पञ्च क्रोध लोभ भीरुत्व हास्य प्रत्याख्यानान्यनुवीचि भाषणं च पञ्च शून्यागार विमोचितावास परोपरोधाकरण भैक्ष शुद्धि सधर्मा विसंवादाः पञ्च स्त्री राग कथा श्रवण तन्मनोहराम निरीक्षण पूर्वरतानुस्मरण प्रश्रेष्ठ रस स्व शरीर संस्कार त्यागाः पञ्च मनोज्ञेन्द्रिय विषय राग द्वेष वर्जनानि पञ्च हिंसादिश्रेहा मुद्रा पायावत्य दर्शनम दुःखमेव वा मैत्री प्रमोद कारुण्य माध्यस्थ्यानि च सत्त्वगुणाधिक्लिश्यमाना विनयेषु जगत्कार्य स्वभावो वा संवेद वैराग्यार्थं प्रमत्त योगात् प्राण व्यप्रोपणं हिंसा असदभिधान मन्वितम् अदत्ता दानं स्तेयम् मैथुनम ब्रह्म मूर्छा परिग्रहः ईशन्यो व्रति अगार्यनगारश्च अनुव्रतो गारे तित्यशान्तार्थ दण्डविरति सामायिक प्रोषधोपवासोपभोग परिभोग परिमाणातिथि संविभाग व्रत संपन्नश्च मारणातिकिं सन्लेखनान् जोषिता शंका कांक्षा विचिकित्सा निर्दृष्टि प्रशंसा संस्तवाः सम्यक् दृष्टिरतिचाराः व्रतशीलेषु पञ्च यथाक्रमम् बन्धवदच्छेदादि भारारोपणान्न पाणनिरोधाः मिथ्योपदेश बहुव्याख्यान कूटलेख क्रियान्यासापहार साकार मन्त्रभेदाः स्तेन प्रयोक्तदान विरुद्ध राज्यादिक्रम हीनाधिक मानोन्मान प्रतिरूपक व्यवहाराः पर विवाह करणे परिग्रहिता गमनानंद
तद्विशेषः इति तत्त्वार्थसूत्रे मोक्षशास्त्रे सप्तमोऽध्यायः। नमो नमः। मिथ्यादर्शनानिवृत्ति प्रमादकषाय योगाबन्धहेतवः सकषायत्वात् जीवः कर्मणो योग्यान् पुद्गलानादत्ते सबन्धः प्रकृतिस्थित्यनुभव प्रदेशास्तद्विधेयः आद्यं ज्ञान दर्शनावरण वेदनीय मोहनीयायुर्नाम गोत्रान्तरायाः पञ्चनवत्यष्टाविंशति चतुर्थी चत्वारिंशत् द्विपञ्चभेदा यथाक्रमः मतिश्रुतावधि मनः पल्ये केवलानां चक्षुरवधि केवलानां निद्रा प्रचला ग्रन्थयश्च सदसद्वेद्ये दर्शन चारित्र मोहनीया कषाय वेदनीयाख्यास्त्री द्विनव षोडशभेदाः सम्यक् मिथ्या ततोभयान्य कषायौ हास्यरतिरतिशोभयजुगुप्सास्त्री पुण्यपुंसक वेदा अनन्तावन्त प्रत्याख्यान संजनन विकल्पाश्चैकशं क्रोधमान माया लोभाः नारद तैलेभ्यों मानुष दैवानि गति जाति शरीरां लोकान् निर्माण बंधन संघात संस्थान संवरण स्पर्श सुगंध वर्णान पूर्व्या गुरु लघुपघात परखाता कपोद्योतोच्छ्वास विहायुगतयः प्रत्येक शरीरत्रस सुभग सुस्वर शुभ सूक्ष्म पर्याप्ति स्थिरागे यशः कीर्ति सेतराणि तीर्थकरत्वञ्च उच्चै नीचैश्च दान लाभ भोगोपभोग वीर्याणाम् आदितस्तिस्रिणां मन्त्रायस्य च त्रिंशत् सागरोपं कोटिकोट्यः परास्थितिः सप्ततिर्मोहनीयस्य विंशतिर्नाम गोत्रयोः त्रयस्त्रिंशत् सागरोपमाण्यायुषः अपरा द्वादश मुहूर्ता वेदनीयस्य नाम गोत्रयोरष्टौ शेषाणां मन्त्रमुहूर्ता विपाकोऽनुभवः स यथानां ततश्च निर्जरा नाम प्रत्ययाः सर्वतो योग विशेषात् सूक्ष्मेषु क्षेत्रावगाः स्थिताः सर्वात्मप्रदेशेष्वनन्तानन्त प्रदेशाः सर्वेऽपि शुभायुर्नाम गोत्राणि पुण्यम् अतोऽन्यत् पापम् इति तत्त्वार्थसूत्रे मोक्षशास्त्रे अष्टमोऽध्यायः। नमो नमः। आश्रम निरोधः संवरः स भुक्ति समिति धर्मापेक्षा परिषद जय चारित्रैः तपसा निर्जना च सम्यक् योग निग्रहो बुद्धिः इन्या भाषैषणादानिक्षेपोत्सर्गाः समितयः उत्तमः क्षमा मार्दवार्जव शौच सत्यसंयम तपस्त्यागः किञ्चन ब्रह्मचर्याणि धर्मः अनित्या शरण संसारे तत्त्वा निर्त्वा शुच्या संवर निर्जरा लोकबोधि दुर्लभ धर्म स्वाख्या तत्काल चिन्तन मनुपेक्षाः मार्गा जीवन निर्जरार्थं परिशोधव्याः करिष्याः शुक्तिपासा शीतोष्णदंश वशत नाज्ञा रतिस्त्रीचर्या विशद्या शय्या क्रोशबद्ध याचनाना रोग तनस्पर्शमल सत्कार पुरस्कार प्रज्ञा ज्ञान दर्शनानि सूक्ष्म सांप्राय छद्मस्थ वीतरागयोश् चतुर्दश एकादश जिनि पादर सांप्राय सर्वे ज्ञाना वर्णे प्रज्ञा ज्ञाने दर्शन मोहान्तराययोर दर्शना लाभो चारित्र मोहे नाज्ञा रतिस्त्री निषद्या क्रोश याचना सत्कार पुरस्काराः वेदनीये शेषाः एकादयो भाज्या युगपदे कस्मिन्नैकोनविंशतेः सामायिकच्छेदोपस्थापना परिहार विशुद्धि सूक्ष्म सांप्राय यथाख्यातविधि चारित्रम् अंशनाम मौदर्य वृत्ति परिसंख्या रस परित्याग विविक्त शय्या संकाय क्लेशा बाह्यं तपः प्रायश्चित्त विनय वैयावृत्य स्वाध्याय वित्सर्ग ध्यानान्युत्तरम् नाम चतुर्दश पंचद्विभेदा यथाक्रमं प्रार्थ्यानात् आलोचन प्रतिक्रमण तदुभय विवेक व्युत्सर्ग तपश्चित् परिहारोपस्थापनाः ज्ञान दर्शन चारित्रोपचाराः आचार्योपाध्याय तपस्वी शैक्षिक ज्ञान गण कुल संघ साधु मनोज्ञाना वाचना प्रचना प्रेक्षाम्नाय धर्मोपदेशाः बाह्याभ्यन्तरोपथ्योः उत्तम संगनस्यैकाग्र चिंता निरोधो ध्यान मान्तर मुहूर्तात् आर्त रौद्र धर्म शुक्लानि परे मोक्ष हेतु आत्ममनोज्ञस्य संप्रयोगे तद्विप्रयोगाय स्मृति समन्वाहारः विपरीतं मनोज्ञस्य वेदनायाश्च निदानञ्च
संक्रांति है। सम्यक दृष्टि श्रावक व्यर्थानंद वियोजक दर्शन मोक्षकोप शमकोप शांत मोक्षपक क्षिंत मोहजिनाः क्रमशो संख्ये गुण निर्जराः कुलाह वपुष कुशील निर्गंत स्नातिका निर्गंधाः संयम श्रुत प्रतिसेवना तीर्थ लिंग देशोपपाद स्थान विकल्पतः साध्याः इति तत्त्वार्थ सूत्रे मोक्ष शास्त्रे नमोऽध्यायः नमो नमः। मोहक्षयाज्ञान दर्शनावर्णान्तराय क्षयाच्च केवलम् तत्र हेतु भाव निर्जराभ्यां कृष्ण कर्म विप्रमोक्षो मोक्षः औपशमिकानि भव्यत्वानाञ्च अन्यत्र केवल सम्यक् ज्ञान दर्शन सिद्धत्वेभ्यः तदनन्तर मूर्ध्वं गच्छत्यालोकान्तात् पूर्वं प्रयोगात् असंगत्वात् बन्धच्छेदात् तथागति परिणामाच्च आवित्त कुलाल चक्रवत् व्यपगत लेपालाम्बु वदेरण्डवीतवदग्निशिखावच्च धर्मास्तिकाया भावात् क्षेत्र कालगति लिंग तीर्थ चारित्र प्रत्येक बुद्ध बोधित ज्ञानावगाहनान्तर संख्यात्म बहुत्वतः साध्याः इति तत्त्वार्थ सूत्रे मोक्ष शास्त्रे दशमोऽध्यायः नमो नमः। अक्षर मात्र पदस्वरहीनं व्यञ्जन संधि विवर्जितरेवं साधु विरत्रमम क्षमितव्यं को न विमुह्यति शास्त्र सहोत्रे दशाध्याये परिचिते तत्त्वार्थे पठिते सति फलं स्यादुपवासस्य भाषितं मुनिपुङ्गवैः तथार्थसूत्रकर्तारं वेदविच्छो